तं विनायकं भक्तावासो स्मरे नित्यम् आयुष्कामार्थसिद्धये प्रथमो वक्रतुण्डं च एकदन्तं द्वितीयं कृष्णपिञ्जाचं गजवक्त्रं चतुर्थकं लम्बोदरं पञ्चमं च षष्ठो विकटमेव च सप्तमो विघ्नराजेन्द्रं धूम्रवर्णं तथाष्टकं नवमं बालचन्द्रं च दशमं विनायकम् एकादशं गणपतिं द्वादशं गजाननं द्वादशैतानिनामानि पठेन्द्ररत्नजलनिलयं सरस्वतीं विद्यार्थी लभते विद्याधनार्थी लभते धनं पुत्रार्थी लभते पुत्रान् लभते गतिं गणपति स्तोत्रं सर्वे मासे फलं लभेत् सर्वैर्सिद्धिं च तेनात्मस्तोत्तरा अष्टोत्तरं हरिं च नित्याय समर्पये तस्य विद्यार्थी